काकुत्स्थस्यानुशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः उत्पपात जलात्तूर्णं महाद्रुमलतावृतः ससागरजलं भित्त्वा बभूवात्युच्छ्रितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः उल्लिखद्भिरिवाम्बरम् तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभम् जातरूपमयैः शृङ्गैः भ्राजमानैर्महाप्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः समुत्थितमसङ्गेन हनूमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्थम् महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः स तदा सादितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य हरेर्वेगम् जहर्षच्चननाद च तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतोरिष्टमना वाक्यम् अब्रवीत् पर्वतः कपिम् मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु सुखं विश्रम्य गम्यताम् राघवस्य कुले जातैः उदतिः परिवर्धितः स त्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेष खमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति तिष्ठ त्वं हरिशार्दूल मयि विश्रम्य गम्यताम् तदिदं गन्धवत् स्वादु कन्दमूलफलं बहु तदा स्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिथिः किल पूजार्हः प्राकृतोऽपि विजानत धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेदवज्रेण ततः शतसहस्रशः स मामुपगतः क्रुद्धो
वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिल्लवणतो ये च प्रक्षिप्तः प्लवगोत्तम गुप्तपक्षः समग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्योऽसि मम मारुते त्वया ममैष सम्बन्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महामते श्रमं मोक्षय पूजां च गृहाण हरिसत्तम प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठः तं नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयता त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशीर्भिरभिनन्दितः अथोर्ध्वं दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेम्बरे भूयश्चोर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्भो जगाम कपिकुञ्जरः तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् प्रशशंसुः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टाः तत्र स्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं धीमान् परितोषात् स गद्गदम् सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि गच्छ सौम्य यथा सुखम् साह्यं कृतं ते सुमहद् विश्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेः कपिः सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया सतत्प्रहर्षमलभद् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्राम सागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मज श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजेष्यत्युपायेन विषादं वागमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्तम् आवृत्येदमुवाचः मम वक्षः प्रतिष्ठस्त्वम् ईश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम्
वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया प्रहृष्टवदनो ब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्ध्वैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं दत्तोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कष्टिदेष वरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना सा नागमाता हनूमतः निविश्य वदनं मेद्य गन्तव्यं वानरोत्तम वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय विपुलं वक्त्रं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु मे वक्त्रं येन मां विषहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् दशयोजनविस्तारो हनुमानभवत्तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाप्यास्यं विंशत्योजनमायतं हनुमांस्तु ततः क्रुद्धः त्रिंशत्योजनमायतः चकार सुरसा वक्त्रं चत्वारिंशत्ततोच्छ्रितं बभूव हनुमान् वीरः पञ्चाशद्योजनोच्छ्रितः चकार सुरसा वक्त्रं षष्ठिं योजनमुच्छ्रितं तदैव हनुमान् वीरः सप्ततिं योजनोच्छ्रितः चकार सुरसा वक्त्रं अशीतिं योजनोच्छ्रितं हनुमाननलप्रख्यो नवतिं योजनोच्छ्रितः चकार सुरसा वक्त्रं शतयोजनमायतं तद्दृष्ट्वा व्यादितं त्वास्यं वायुपुत्रः स बुद्धिमान् दीर्घजिह्वं सुरसया सुभीमं नरकोपमं ससंक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽविपद्याथ तद्वक्त्रं निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेही राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं साधु साध्विति भूतानि प्रशशंसुस्तदा हरिं ससागरमनादृश्यम् अभ्येत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पदगैश्च निषेविते चरिते कैशिकाचार्यैः ऐरावत निषेविते सिंहकुञ्जरशार्दूल पदगोरगवाहनैः विमानैः सम्पतद्भिश्च
विमलैः समलङ्कृते वज्राशनिः समस्पर्शैः पावकैरिव शोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरधिष्ठिते वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते महर्षिगणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वृते जगामवायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्राकर्षन्मारुतो यथा काला गुरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेऽम्बरं निरालम्बं पक्षयुक्त इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं मम महासत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कपिः ददर्श समहासत्त्वम् उत्थितं लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृतानना कपिराज्ञा यथा ख्यातं सत्त्वमद्भुतदर्शनं छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य सा कायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालाम्बरसन्निभं घनराजीव गर्जन्ति वानरं समभिद्रवत् स ददर्श ततस्तस्य विकृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विकृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाकपिः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पाताथ वेगेन मनः सम्पाद विक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः कपिप्रवीरो वेगेन ववृते पुनरात्मवान् हृतरुत्साहनुमता पपात विधुराम्भसि स्वयंभुवैव हनुमान् सृष्टस्तस्या निपातने तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमूचुः प्लवगोत्तमं भीममद्य कृतं कर्म महासत्त्वं त्वया हतं साधयार्थमभिप्रेतम् अरिष्टं प्लवतां वर यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु निसीदति सतैः सम्पूजितः पूज्यः प्रतिपन्नः प्रयोजनैः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु
सर्वतः परिलोकयन् योजनानां शतस्यान्ते वनराजीं ददर्श सः ददर्श्च सपतन्नेव विविधद्रुमभूषितं द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपान् सागरानूपजान्द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयत् स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारमतिमान्मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युः इति मेने महामतिः ततः शरीरं संक्षिप्य दद्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नि कपिस्तु तस्मिन् निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काममरावतीमिव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः जानकीकान्तस्मरणं जय जय राम राम आञ्जनेय महाराज की जय।